जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं वाङ्मयममृतं जगत् पिबति। अत्र इदानीं यमः आगत्य सत्यवतः प्राणान् नयन्नस्ति। तदा सावित्री तम् अनुसरति। सावित्री अतीव दुःखार्था, इत्युक्ते सा पतिव्रता इति कारणेन यदा सत्यवतः प्राणान् यमः नयति तदानीं सा यमस्य पृष्ठतः एव यमम् अनुसरन्ती सापि गच्छति। तथा अनुसरन्तीं सावित्रीं दृष्ट्वा यमः इदानीं वक्तुम् आरम्भं करोति। इतः आरभ्य यमस्य सावित्र्याः च संवादः अत्र अस्ति। अतीव मनोहरः प्रसङ्गः एषः। यमः उवाच निवर्तगच्छ सावित्रि कुरुष्वास्यौर्ध्वदैहिकं कृतं भर्तुस्त्वया नृण्यं यावद्गम्यं गतं त्वया। अत्र बहूनि लघूनि वाक्यानि सन्ति। निवर्त गच्छ सावित्री कुरुष्व अस्य और्ध्वदैहिकं कृतं भर्तुः त्वया आनृण्यं यावद्गम्यं गतं त्वया। यम क्षम्यतां, तत्र किञ्चित् द्वित्रेभ्यः दिनेभ्यः मम किञ्चित् अस्वास्थ्यमस्ति इति कारणेन किञ्चित् कासः। किन्तु चिन्ता कापि नास्ति, मध्ये मध्ये एवं कासः आगच्छेत् तावदेव। सावित्रीं सः वदति त्वं निवर्त। वस्तुतः निवर्त इति अत्र आर्षप्रयोगः, निवर्तस्व इति पाणिनीयप्रयोगः भवति। यतोहि निवर्तते इति आत्मनेपदी रूपम्, आत्मनेपदी क्रियापदं भवति, तस्य निवर्तस्व इति भवति लोट्लकारे। इत्युक्ते प्रतिगच्छतु इत्यर्थः। निवर्तस्व इत्युक्ते प्रतिगच्छतु। गच्छ हे सावित्री, कुरुष्व अस्य और्ध्वदैहिकम्। और्ध्वदैहिकम् इत्युक्ते मरणानन्तरम् और्ध्वदैहिकानि कर्माणि सन्ति खलु, अन्त्यक्रियाः, अन्त्येष्टिः इति यदुच्यते, तानि कर्माणि करोतु। एतस्य और्ध्वदैहिकं कर्म यत् करणीयमस्ति, मरणानन्तरम् एतस्य और्ध्वदैहिकं कर्म यत् करणीयमस्ति तत् कुरुष्व। कृतं भर्तुः त्वया आनृण्यं। भर्तुः त्वया आनृण्यं कृतम्। आनृण्यम् इत्युक्ते ऋणविमुक्तिः इति। इदानीं भर्तुः विषये भवत्याः किमपि ऋणं नास्ति। इत्युक्ते भर्तुः विषये भवत्या यद्यत् करणीयमस्ति, यद्यत् करणीयमासीत् तत्सर्वं भवत्या कृतम् इति कारणेन भवत्या भर्तुः विषये आनृण्यं सम्पादितम्। इत्युक्ते भर्तुः विषये भवत्याः यद्यद् ऋणमस्ति तत् तेभ्यः सर्वेभ्योऽपि ऋणेभ्यः भवती इदानीं मुक्ता सञ्जाता। एवमेव यावद् गम्यं गतं त्वया, यावत्पर्यन्तं भवत्या सत्यवता सह गन्तव्यं तावत्पर्यन्तं भवत्या गतं, त्वया तावत्पर्यन्तं गतम्। इत्युक्ते पत्नी सती अथवा पत्न्याः सत्याः भवत्याः यावत् कर्तव्यमस्ति, पत्या सह यावद्दूरं भवत्या गन्तव्यं तावत्पर्यन्तं तावद्दूरं भवत्या गतम्। अतः भवत्या सर्वमपि कर्तव्यं समापितमस्ति, सर्वमपि कर्तव्यं भवत्या निर्वर्तितमस्ति इति यमः वदति। तदा सावित्री वदति। सावित्र्युवाच यत्र मे नीयते भर्ता स्वयं वा यत्र गच्छति मया च तत्र गन्तव्यमेष धर्मः सनातनः। अत्र एष धर्मः सनातनः इति अयं भागः पुनः पुनः आवर्तते अत्रापि। इत्युक्ते शाश्वतः धर्मः इति अर्थः। सनातनः इत्युक्ते सर्वदा विद्यमानः इति। तत्र
अद्यतनः इति वयं वदामः। श्वस्तनः, अद्यतनः, इदानीन्तनः, ह्यस्तनः इत्युक्ते अद्यतनः इत्युक्ते अद्य विद्यमानः, अद्य भवः अद्यतनः, श्वः भवः श्वस्तनः। तद्वदेव सना इत्यस्य अर्थः सदा इति, इत्युक्ते सर्वदा इत्यर्थः। सदा सना इति एतयोः द्वयोरपि समानः अर्थः। तर्हि सदा भवः इत्यस्मिन् अर्थे सदातनः अथवा सनातनः, एवञ्च सदातनः सनातनः इति समाने अर्थे भवति पदद्वयमपि। अतः सनातनः इत्यस्य अर्थः सर्वदा विद्यमानः इति। अतः एषः सनातनः धर्मः इत्यस्य अर्थः एषः सर्वदा विद्यमानः, अर्थात् एषः शाश्वतः धर्मः इति। कः धर्मः? यत्र मे नीयते भर्ता स्वयं वा यत्र गच्छति मया च तत्र गन्तव्यम्, एष एव धर्मः। मम भर्ता यत्र नीयते, भवता मम भर्ता यत्र नीयते इत्युक्ते भवान् मम भर्तारं यत्र नयति, स्वयं वा यत्र गच्छति, मम भर्ता यत्र स्वयं गच्छति, स्वयं सः यत्र गच्छति अथवा तम् अन्ये यत्र नयन्ति तत्र मया गन्तव्यम्, एषः एव सनातनः धर्मः इति वदति। तपसा गुरुभक्त्या च भर्तुः स्नेहादुव्रतेन च तव चैव प्रसादेन न मे प्रतिहता गतिः। सामान्यतः काचित् पतिव्रता अथवा या कापि भवतु पत्युः मरणपर्यन्तमेव पतिम् अनुसर्तुं शक्नोति। तस्य मरणानन्तरं तु तस्य मार्गः भिन्नः, एतस्याः मार्गः भिन्नः। इत्युक्ते एषा मरणं प्राप्तुं शक्नुयात्, किन्तु सः यत्र गच्छति तत्रैव एषापि गच्छति इति कोऽपि नियमः नास्ति। तेषां तेषां कर्मफलानुगुणं ते ते तत्र तत्र गच्छन्ति। अतः पत्नी काचित् पत्युः मरणपर्यन्तमेव तम् अनुसर्तुं शक्नोति, किन्तु अत्र इदानीं कीदृशी स्थितिः सञ्जाता? पत्युः मरणानन्तरमपि अहं सजीवा एव पतिम् अनुसर्तुं शक्नोमि, तत्र मम गतिः न प्रतिहता। प्रतिहता इत्युक्ते अवरुद्धा इति। केन कारणेन? तपसा। तत्र सा कारणानि वदति। इदानीम् अहं मम पतिम् अनुसरन्ती अहं भवता सह आगन्तुं केन कारणेन समर्था अस्मि इति चेत् तत्र कारणानि सा वदति। तपसा एकं कारणं तपः, मया तपः आचरितम् एकं कारणं। गुरुभक्त्या, अत्र गुरुः इति शब्दस्य पिता अथवा श्वशुरः इत्यर्थः भवति। गुरुः इत्यपि अर्थः, आचार्यः इत्यपि अर्थः अस्ति, किन्तु सामान्यतः एतादृशसन्दर्भेषु गुरुः इति पितरम् उद्दिश्य अथवा श्वशुरम् उद्दिश्य उच्यते। अत्र एषा तु पितुः सेवामपि कृतवती, श्वशुरस्यापि सेवां कृतवती, अतः गुरुभक्तिं तु सा दर्शितवती एव। तथा च भर्तुः स्नेहात्, भर्तृविषये अहं स्नेहं दर्शितवती, भर्तुः विषये अहं प्रीतिं दर्शितवती, प्रेम दर्शितवती, तदेकं कारणम्। व्रतेन, व्रतस्य पालनं तु वयं जानीमः, तत्र गतेषु केषुचित् दिनेषु सा अतीव कठिनं व्रतं पालितवती आसीत्, तदपि एकं कारणं। तव चैव प्रसादेन, इतोप्येकं कारणमस्ति, तव प्रसादः, तव अनुग्रहः। इति एतेभ्यः सर्वेभ्यः कारणेभ्यः अहं पत्युः मरणानन्तरमपि तम् अनुसर्तुं समर्था अस्मि, तम् अनुसर्तुम् अहं शक्नोमि। तपसा गुरुभक्त्या च भर्तुः स्नेहादुव्रतेन च तव चैव प्रसादेन न मे प्रतिहता गतिः। अनन्तरं प्राहुः साप्तपदं मैत्रं बुधास्तत्त्वार्थदर्शिनः मित्रताञ्च पुरस्कृत्य किञ्चिद् वक्ष्यामि तच्छृणु। इदानीं सा इतोपि आत्मीयतां वर्धयन्ती अस्ति।
तत्र सा किं कारणं वदति इति पश्यन्तु। एतत्तु अत्यन्तं स्वारस्यकरम्। प्राहुः साप्तपदं मैत्रम्। मैत्रम् इत्युक्ते मैत्री इत्यर्थः। मैत्री इत्यर्थः, स्नेहः इत्यर्थः। स्नेहः कीदृशः इत्युक्ते साप्तपदं भवति। स्नेहः साप्तपदः भवति। साप्तपदम् अथवा साप्तपदीनम् इत्यपि उच्यते। तत्र पाणिनेः एकं सूत्रमेव अस्ति, साप्तपदीनं सख्यम् इति। इत्युक्ते सख्यम् इत्यस्मिन् अर्थे साप्तपदीनम् इति एकं पदम्। इत्युक्ते यदा केनचित् सह सप्तपदानि वयं चलामः तर्हि तेन सह सख्यं भवति इत्यर्थः तस्य। तत्र सप्तपदी इति, तत्र विवाहप्रक्रियायां सप्तपदी इति या भवति, सा सप्तपदी अपि स्नेहसम्पादनार्थम् इति एवं कश्चन विचारः अस्ति। इत्युक्ते अन्ततो गत्वा तात्पर्यं किं, यदि केनचित् सह सप्तपदानि यावत् गच्छामः तर्हि तेन सह मैत्री भवति। इदानीं भवता सह मया सप्तपदानि यावत् चलितम् इति कारणेन वस्तुतः भवान् कश्चित् देवः, अहं काचित् मानुषी अस्मि, एषा वस्तुस्थितिः। किन्तु इदानीमत्र विशेषरूपेण किं जातं, भवता सह सप्तपदानि यावत् अहं चलितवती इति कारणेन भवता सह मम सख्यमपि सञ्जातम्। तदेव अत्र उच्यते, प्राहुः साप्तपदं मैत्रं बुधाः तत्त्वार्थदर्शिनः। तत्त्वार्थदर्शिनः इत्युक्ते परमार्थतत्त्वस्य द्रष्टारः ये बुधाः। बुधाः इत्युक्ते विद्वांसः ये सन्ति, ते मैत्रं साप्तपदम् इति वदन्ति। इत्युक्ते स्नेहः साप्तपदीनः, स्नेहः साप्तपदः, सप्तैः क्षम्यतां सप्तभिः पदैः प्राप्तुं शक्यः। साप्तपदः इति शब्दस्य अर्थः सप्तभिः पदैः प्राप्तुं शक्यः इति एवं वदन्ति। तेन कारणेन मित्रताञ्च पुरस्कृत्य आवयोः इदानीं सख्यं सञ्जातम्, आवयोः इदानीं मैत्री सञ्जाता। एतदपि पुरस्कृत्य, एतदपि मनसि निधाय किञ्चित् वक्ष्यामि, अहं किमपि भवन्तं वक्तुम् इच्छामि इदानीं, तत् शृणु। इदानीं भवता श्रोतव्यमेव। इदानीं सा कृपया एतत् भवता श्रोतव्यम् इति निवेदनं न कुर्वती अस्ति, अपि तु इदानीं सख्यं सञ्जातम् इति कारणेन एतत् शृणु इति आदेशं कुर्वती अस्ति इदानीम्। अनन्तरं नानात्मवन्तस्तु वने चरन्ति धर्मं च वासं च परिश्रमं च विज्ञानतो धर्ममुदाहरन्ति तस्मात् सन्तो धर्ममाहुः प्रधानम्। एतेन श्लोकेन धर्मस्य प्राधान्यम् उच्यते तावदेव। नानात्मवन्तस्तु वने चरन्ति। नानात्मवन्तः, क्षणमेकम् एतस्य अनुवादमेकवारं पश्यामि। समर्थ हैं महात्मा लोग विवेक विचार से ही धर्म प्राप्ति बताते हैं।
अस्तु। नानात्मवन्तस्तु वने चरन्ति। नानात्मवन्तः अत्र आत्मन् शब्दस्य वस्तुतः आत्मा इत्यर्थः न, अपि तु यतोहि आत्मा इति शब्दस्य अनेके अर्थाः सन्ति। इन्द्रियम् इत्यपि अर्थः अस्ति, मनः इत्यस्ति, शरीरम् इत्यस्ति। तत्र अस्माकं शरीरे यद्यदस्ति तेषां सर्वेषामपि कृते आत्मा इति शब्दस्य प्रयोगः कृतः। अतः नानात्मवन्तः इति तत्र अनुवादं पश्यामः चेत् ये जितेन्द्रियाः सन्ति तादृशाः इत्यर्थः दत्तः। क्षम्यताम्, अत्र जिन्होने क्षम्यताम् अत्र तु क्षम्यताम्, नाना आत्मवन्तः इति न वक्तव्यं, न अनात्मवन्तः इति वक्तव्यम्। तत्र शब्दमहम् अन्यथा गृहीतवान्। न अनात्मवन्तः इति अत्र प्रयोगः स्वीकरणीयः। अनात्मवन्तः आत्मवान् इति शब्दः, अत्र आत्मा इति शब्दस्य इन्द्रियाणि मनः च इत्येव अर्थः। तर्हि आत्मवान् इति शब्दस्य इन्द्रियाणि मनः च यस्य वशे सन्ति तादृशः आत्मवान् इति, ते आत्मवन्तः। अनात्मवन्तः इत्युक्ते ये तादृशाः न, ते अनात्मवन्तः इत्युक्ते येषाम् इन्द्रियाणि मनः च अधीने न सन्ति तादृशाः अनात्मवन्तः। इदानीं पुनः तस्य निषेधः इत्युक्ते तस्य भेदः उच्यते। न अनात्मवन्तः इत्युक्ते ये तादृशाः न इत्युक्ते किं, पुनः आत्मवन्तः इत्येव अर्थः सिद्धः। तर्हि न अनात्मवन्तः इत्युक्ते आत्मवन्तः इत्यर्थः। इत्युक्ते इन्द्रियाणि मनः च येषाम् अधीने सन्ति ते तादृशाः किं कुर्वन्ति, वने चरन्ति। धर्मञ्च वासञ्च परिश्रमञ्च, ते धर्मं चरन्ति, वासञ्च परिश्रमञ्च। वासञ्च परिश्रमञ्च इत्युक्ते ते वनवासं कुर्वन्ति, परिश्रमं कुर्वन्ति इति अत्र तात्पर्यं स्वीकरणीयम्। विज्ञानतो धर्मम् उदाहरन्ति। विज्ञानतः, विज्ञानम् इत्युक्ते विशिष्टं ज्ञानम् इत्यर्थः। तदपि कीदृशम्, अनुभवात्मकं ज्ञानम् इति। इत्युक्ते स्वानुभवेन ते धर्मम् उदाहरन्ति इति अत्र तात्पर्यं सिद्ध्यति। तस्मात् सन्तः धर्ममाहुः प्रधानम्। एतेन कारणेन सन्तः धर्ममेव प्रधानम् आहुः, धर्मः एव प्रधानः इति वदन्ति। इत्युक्ते किं, ये इन्द्रियनिग्रहं कृतवन्तः, ये च मनोनिग्रहं कृतवन्तः, ते सर्वदा धर्मम् अनुसरन्ति। ते धर्मं साक्षात् कृतवन्तः च, ते धर्मम् आत्मसात् कृतवन्तः इति कारणेन सः धर्मः एव अतीव श्रेष्ठः इति सन्तः वदन्ति, विद्वांसः वदन्ति इति अत्र तात्पर्यम्। अनन्तरम् एकस्य धर्मेण सतां मतेन सर्वे स्म तं मार्गमनुप्रपन्नाः। मा वै द्वितीयं मा तृतीयं च वाञ्छे तस्मात् सन्तो धर्ममाहुः प्रधानम्। क्षणं स्थीयताम्, यत्
अत्र एतस्य अत्र अस्मिन् सन्दर्भे एतस्य औचित्यं किम् इति अहं न जानामि। अत्र एवम् उच्यते एकस्य धर्मेण सतां मतेन एकस्य धर्मेण। अत्र एकस्य धर्मेण इत्यस्य एकस्य वर्णस्य, वर्णः इत्युक्ते अत्र ब्राह्मणः क्षत्रियः वैश्यः शूद्रः इत्येवं चत्वारः वर्णाः ये सन्ति तेषां एकस्य वर्णस्य धर्मेण वयं सर्वे तं मार्गम् अनुप्रपन्नाः। एकस्य धर्मेण सतां मतेन इत्युक्ते एकस्य वर्णस्य धर्मः एव सतां मतः। इत्युक्ते एकस्य वर्णस्य धर्मः इत्युक्ते स्वस्ववर्णस्य धर्मः इति अत्र तात्पर्यं स्यात् प्रायः। इत्युक्ते सर्वैरपि स्वस्ववर्णस्य धर्मः पालनीयः, तदेव सतां मतं। सतां मतम् इत्युक्ते सताम् अभिमतं। सताम् इत्युक्ते ये साधुपुरुषाः सन्ति तेषाम् अभिमतम् इति कारणेन तं धर्मम् इत्युक्ते वर्णधर्मम् इति अर्थः अत्र। इत्युक्ते अस्य एतस्य वर्णस्य एषः धर्मः इत्येवं धर्मव्यवस्था या परिकल्पिता तादृशं धर्मं वयं सर्वे अनुप्रपन्नाः, वयं सर्वे आश्रयन्तः स्मः, वयं सर्वे अनुसरन्तः स्मः। मा वै द्वितीयं मा तृतीयं च वाञ्छे। अहं द्वितीयं वा तृतीयं वा धर्मं न वाञ्छे। द्वितीयं वा तृतीयं वा इत्युक्ते अत्र अन्ततो गत्वा तात्पर्यं सिद्ध्यति स्ववर्णस्य यः धर्मः तस्मात् भिन्नं धर्मं यं कमपि भिन्नं धर्मम् अहं न वाञ्छे। तस्मात् सन्तः धर्मं प्रधानम् आहुः, सन्तः धर्ममेव प्रधानं वदन्ति इति। कीदृशं धर्मम् अत्र व्याख्याने दत्तं, तन्नाम अनुवादे दत्तं वर्णाश्रमधर्मम् इति। वर्णाश्रमधर्मः न वर्णधर्मः। इत्युक्ते चातुर्वर्ण्यधर्मः यः अस्ति तं धर्मं प्रधानं वदन्ति सन्तः इति। कदाचित् अग्रे सम्बन्धः स्यात् कोऽपि, पश्यामः किम् इति। एतस्याः एतां वचनं श्रुत्वा यमः वदति, यम उवाच निवर्ततुष्टोऽस्मि तवानया गिरा स्वराक्षरव्यञ्जनहेतुयुक्तया वरं वृणीष्वेह विनास्य जीवितं ददानि ते सर्वमनिन्दिते वरम्। तुष्टोऽस्मि अहं तुष्टोऽस्मि तवा अनया गिरा, तव अनया गिरा, अनया वाचा, अनेन वचनेन, एतावत्पर्यन्तं त्वया यद्वचनम् उक्तम् अनेन वचनेन अहं तुष्टः अस्मि। इदानीं त्वं निवर्त इत्युक्ते त्वं निवर्तस्व, त्वं प्रतिगच्छ। इदानीम् एतावत्पर्यन्तं त्वया उक्तं वचनं कीदृशमासीत्? स्वराक्षरव्यञ्जनहेतुयुक्तया। स्वराक्षरं व्यञ्जनाक्षरम् इत्यादिकमपि तत्र अतीव युक्तानि आसन् इति। तत्र युक्तया इति शब्दस्य युक्त्या युक्तं, क्षम्यतां, हेतुयुक्तया। स्वराक्षरेण व्यञ्जनाक्षरेण हेतुना च। हेतुः इति शब्दस्य अत्र युक्तिः इत्यर्थः दत्तः, लाजिक् इत्यर्थः हेतुः इत्युक्ते तव वाक्ये स्वराक्षराणां सम्यक् प्रयोगः कृतः, व्यञ्जनाक्षराणां सम्यक् प्रयोगः कृतः, अपि च युक्तियुक्तान्येव वाक्यानि त्वया उक्तानि इति कारणेन तव एतादृश्या वाचा अहं तुष्टः अस्मि। वरं वृणीष्वेह विनास्य जीवितम्। अस्य जीवितं विना अन्यं वरं वृणीष्व। भवती यं कमपि वरं प्रष्टुं शक्नोति, किन्तु एतस्य जीवितं विहाय, एतस्य जीवितं विना अन्यं यं कमपि वरं त्वं वरयितुं शक्नोति। यं कमपि वरं त्वं वृणीष्व।
ददानि ते सर्वम् अनिन्दिते वरम। हे अनिन्दिते, अनिन्दिते इत्युक्ते अतीव परिशुद्धे। तुभ्यम् अहं सर्वं वरं ददानि। ददानि इति अत्र लोट्लकार प्रयोगः। लोट्लकारे उत्तमपुरुषे एकवचनम्। तदा सावित्री वदति। सावित्री उवाच च्युतस्वराज्यात् वनवासमाश्रितो विनष्टचक्षुः श्वशुरो ममाश्रमे सलब्धचक्षुर्बलवान् भवे नृपस्तव प्रसादाज्ज्वलनार्कसन्निभः। स्वराज्यात् च्युतः वनवासम् आश्रितः विनष्टचक्षुः मम श्वशुरः मम आश्रमे यः इदानीं वसति सः लब्धचक्षुः बलवान् भवेत् नृपः। इदानीं तस्य स्थितिः कीदृशी? मम श्वशुरस्य इदानीं कीदृशी स्थितिः? स्वराज्यात् च्युतः, राज्यभ्रष्टः सञ्जातः, वनवासम् आश्रितः, इदानीं वने वासं कुर्वन् अस्ति। विनष्टचक्षुः, सः चक्षुः सः इदानीं नष्टचक्षुः अस्ति। तस्य चक्षुः लुप्तमस्ति, तस्य दृष्टिशक्तिः अपगता अस्ति। तादृशः यः मम श्वशुरः अस्ति आश्रमे इदानीं, सः लब्धचक्षुर्भवेत्, दृष्टिशक्तिं पुनः प्राप्नुयात्, बलवान् भवेत्। इदानीं दुर्बलः सञ्जातः, सः बलवान् भवेत्, नृपः भवेत्, पुनः राजा भवेत्। तव प्रसादात् ज्वलनार्कसन्निभः, सः कीदृशः भवेत्? ज्वलनार्कसन्निभः इत्युक्ते यः अर्कः, यः सूर्यः, क्षम्यतां, ज्वलनः इति अत्र शब्दः, अर्कः इति अपरः शब्दः। ज्वलनः इत्यस्य अग्निः इत्यर्थः, अर्कः इत्युक्ते सूर्यः इत्यर्थः। ज्वलनेन अर्केण सह समानः, ज्वलनेन अर्केण च समानः ज्वलनार्कसन्निभः। तादृशः सः भवेत्, तादृशः सः राजा भवेत् तव प्रसादात्। इत्युक्ते एवं भवतु इति भवान् अनुग्रहं करोतु इति सा वदति। यम उवाच ददानि तेऽहं तमनिन्दिते वरं यथा त्वयोक्तं भविता च तत्तथा तवाध्वनाग्लानिमिवोपलक्षये निवर्त गच्छस्व न ते श्रमो भवेत्। ददानि तेऽहं तम् अनिन्दिते वरं। हे अनिन्दिते, ते इत्युक्ते तुभ्यम् अहं तं वरं ददानि इत्युक्ते दास्यामि इति तात्पर्यम्। अत्रापि लोट्लकारः एव। यथा त्वयोक्तं भविता च तत्तथा। भवत्या इदानीं यत् पृष्टं, भवत्याः या अपेक्षा इदानीम् उक्ता तदेव भविष्यति। यथा त्वयोक्तं तथा भविता। भविता इति अत्र लुट्लकारः। तत्र भविष्यत्काले लृट्लकारः प्रसिद्धः, भविष्यति, भविष्यतः, भविष्यन्ति इति। तथैव अन्यः कश्चन लकारः अस्ति तत्र भविष्यत्काले, तृतीयः लकारः लुट्लकारः इति। यथा भविता, भवितारौ, भवितारः, भवितासि, भवितास्थः, भवितास्थ, भवितास्मि, भवितास्वः, भवितास्मः इत्येवं तस्य रूपाणि भवन्ति। भविष्यति इत्येव तात्पर्यम्। अनद्यतन भविष्यत्काले भविता इति रूपम् इति तत्र पाणिनीयव्यवस्था। इत्युक्ते यथा त्वया उक्तं तथा भविता इत्युक्ते भविष्यति। तव अध्वना ग्लानिम् इव उपलक्षये। अध्वना इत्युक्ते मार्गेण, इत्युक्ते मार्गे प्रयाणं कृतं भवत्या इति कारणेन ग्लानिम् इव उपलक्षये। ग्लानिः इत्युक्ते श्रान्तिः, आयासः। भवत्याः इदानीं श्रान्तिः जाता इति अहं चिन्तयामि, उपलक्षये इति एवम् अहं चिन्तयामि। अतः निवर्त गच्छस्व न ते श्रमो भवेत्, तव श्रमः न भवेत्, अतः
निवर्त गच्छस्व। अत्र पश्यन्तु स्वारस्यं, तत्र निवर्त इति गच्छस्व इति च लोट्लकारे मध्यमपुरुषे एकवचने प्रयोगः कृतः। वस्तुतः निवर्त इति अत्र परस्मैपदी प्रयोगः कृतः। वस्तुतः निवर्त इति आत्मनेपदी, तत् सः धातुः आत्मनेपदी अस्ति। तथैव गमधातुः परस्मैपदी अस्ति, किन्तु अत्र गच्छस्व इति आत्मनेपदी प्रयोगः कृतः। इत्युक्ते आर्षप्रयोगे सामान्यतः एवं परस्मैपदी आत्मनेपदी भवति, आत्मनेपदी परस्मैपदी भवति। एवं व्यत्यासः सर्वदापि सञ्जायते। भवतु नाम अग्रे। इदानीं सावित्री वदति, श्रमः कुतो भर्तृसमीपतो हि मे, यतो हि भर्ता मम सा गतिर्ध्रुवा। यतः पतिं नेष्यसि तत्र मे गतिः, सुरेश भूयश्च वचो निबोध मे। कुतः श्रमः, कथं मम श्रमः भवितुमर्हति? भर्तृसमीपतः, मम भर्तृसमीपतः इत्युक्ते मम भर्ता समीपे अस्ति इति कारणेन कथं मम श्रमः भवितुमर्हति? यतो हि भर्ता मम सा गतिर्ध्रुवा। यतः इत्युक्ते यत्र इति, यत्र मम भर्ता भवति तत्रैव मम गतिः, सा एव मम गतिः। ध्रुवा, ध्रुवा इत्युक्ते एतत् निश्चितं, निश्चयेन एवमेव इति। यतः पतिं नेष्यसि तत्र मे गतिः। अत्र यतः इत्युक्ते यत्र इत्यर्थः पुनः, यतोहि तत्र तसिल् प्रत्ययः वस्तुतः सर्वेष्वपि विभक्त्यर्थेषु भवितुमर्हति। वयं तु सामान्यतः तसिल् प्रत्ययान्तस्य प्रयोगं पञ्चम्यर्थे कुर्मः। पञ्चम्याः तसिल् इत्येव वस्तुतः प्रसिद्धं सूत्रम्, किन्तु अन्यविभक्त्यर्थेष्वपि तस्य प्रयोगः तत्र तत्र दृश्यते। अतः यतः इति शब्दस्य अत्र यस्मिन् अथवा यत्र इति अर्थः अस्माभिः स्वीकरणीयः। यतः पतिं नेष्यसि तत्र मे गतिः, यत्र भवान् मम पतिं नयति तत्रैव ममापि गतिः, तत्रैव मयापि गन्तव्यम्। सुरेश भूयश्च वचो निबोध मे। हे सुरेश, सुरेश इत्युक्ते सुराणामीशः, देवानामीशः। भूयश्च मम वचः निबोध, मम वचनं जानातु। निबोधति, निबोधति इत्युक्ते जानाति इति। तस्य लोट्लकारे मध्यमपुरुषे एकवचनरूपमेतत् निबोध इति। अग्रे सतां सकृत्सङ्गतमीप्सितं परं, ततः परं मित्रमिति प्रचक्षते। न चाफलं सत्पुरुषेण सङ्गतं, ततः सतां सन्निवसेत् समागमे। एकक्षणं तस्य अनुवादं पश्यामि एकवारम्। इदानीं सः पुनः वदन्ती अस्ति, सतां सकृत्सङ्गतमपि ईप्सितं परम्। सताम् इत्युक्ते सज्जनानाम् एकवारं सज्जनानां सङ्गः अपि परम् ईप्सितं भवति। परम् ईप्सितम् इत्युक्ते अत्यन्तम् इष्टम् इत्युक्ते सर्वेपि एतद् इच्छन्ति। सज्जनानाम् एकवारं वा सज्जनानां सङ्गः भवेत् इति सर्वेपि इच्छन्ति। ततः परं मित्रमिति प्रचक्षते, तैः सह मित्रत्वं। ततः परम् इत्युक्ते तदनन्तरम् इति न, ततोपि श्रेष्ठम् इति। यतोहि परम् इति शब्दस्य श्रेष्ठम् इति अर्थः अस्ति, अतः ततः परम् इत्युक्ते तदपेक्षयापि श्रेष्ठम् इति। इत्युक्ते सज्जनानां सङ्गः एव श्रेष्ठः, तैः सह मित्रता इतोपि श्रेष्ठा। न चाफलं सत्पुरुषेण सङ्गतं,
सत्पुरुषेण संगतम् इत्युक्ते सत्पुरुषेण संगतम् इत्युक्ते तत्र संगः इत्यर्थः। सत्पुरुषेण संगतम् इत्युक्ते सत्पुरुषेण संगः न अफलम्। अफलम् इत्युक्ते निष्फलम् इति। न च अफलम्। सत्पुरुषैः सह संगः कृतः चेत् कदापि सः निष्फलः न भवति, किमपि तस्य उत्तमं फलं प्राप्यते एव। ततः सतां सन्निवसेत् समागमे। ततः इत्युक्ते तेन कारणेन, सतां सन्निवसेत्, सतां समागमे सन्निवसेत्। सज्जनानां सहवासे एव सर्वदापि वासः कर्तव्यः। सज्जनानां संगे एव सर्वदापि वासः कर्तव्यः इति वदति। अस्तु, अद्य तत्र मम कण्ठस्य किञ्चित् क्लेशः अस्ति इति कारणेन अधिकं वक्तुं किञ्चित् कष्टमस्ति। अतः अत्र वयं समापयितुं शक्नुमः। भवन्तः प्रश्नान् प्रष्टुं शक्नुवन्ति यथेष्टम्। इतः अग्रे वयम् अग्रिमकक्षायाम् अनुवर्तयामः। अस्तु महोदय। Anybody, any questions? विजया भगिनी। नमस्ते महोदय। नमस्ते विजया भगिनी, पृच्छतु। पाठस्य विषये कोऽपि प्रश्नः नास्ति, परन्तु भवान् अद्य 20तमश्लोके शतषष्ठेः उपयोगं कृतवान्, पत्न्याः सत्याः इति। सत्यम्, आम्। तस्य अन्यम् उदाहरणमपि वदति वा कृपया? यथा तदा मया किम् उक्तमासीत्? एकक्षणं, तं श्लोकम् उद्घाटयामि, तदानीं मया स्मर्येत। अहम् एवमेव जानामि, सतिसप्तमी इव एव शतषष्टिः भवति इति, परन्तु कदापि तस्य उपयोगं न कृतवती, अतः पृच्छामि। न, वस्तुतः शतः षष्ठी इति प्रसिद्धं प्रसिद्धा या अस्ति, तस्याः प्रयोगः सतिसप्तम्यर्थे एव भवति, किन्तु किञ्चित् विशिष्टसन्दर्भे। उदाहरणार्थम् इदानीमहम् एवं वदामि, यदा भवती पश्यन्ती आसीत् तदा चोरः धावितवान्, अथवा तदा चोरः स्यूतम् अपहृतवान्। उदाहरणार्थम् एवमस्ति इदानीं वाक्यम्। यदा भवती पश्यन्ती आसीत् तदा एव चोरः स्यूतम् अपहृतवान् इति प्रयोगः। एषः सामान्यप्रयोगः। अत्र इदानीं सतिसप्तमी प्रयोगः भवति, भवत्यां पश्यन्त्यां सत्यां चोरः स्यूतम् अपहृतवान्। भवत्यां पश्यन्त्यां सत्यां चोरः स्यूतम् अपहृतवान् इति। एषः सामान्यप्रयोगः, सतिसप्तमी प्रयोगः। किन्तु अस्मिन् विशिष्टसन्दर्भे षष्ठीप्रयोगः अपि कर्तुं शक्यते। पश्यन्त्याः एव भवत्याः चोरः स्यूतम् अपहृतवान् इति। तस्य तात्पर्यं किम्? अत्र यदा चोरः अनादरं करोति, अनादरः इत्युक्ते पश्यन्तीं भवतीम् अविगणय्य, इत्युक्ते पश्यन्तीं भवतीं न गणयत्येव, पश्यन्त्याः भवत्याः उपेक्षां कृत्वा सः नयति इति। एषः एव अनादरः इति। एतादृशः अनादरः यत्र विवक्षितः तत्र सतिसप्तमी स्थाने शतषष्ठी अपि प्रयोक्तुं शक्यते। इत्युक्ते पश्यन्त्याः एव भवत्याः चोरः स्यूतम् अपहृतवान् इति। एषा वस्तुतः शतषष्ठी इति प्रसिद्धा, किन्तु मया प्रयुक्ता षष्ठी वस्तुतः शतषष्ठी इति न।
तत्र तु केवलं द्वयोर्मध्ये विशेषणविशेष्यभावः तावदेव। अस्तु तत्र मया किमुक्तमासीत्? पत्न्या सत् पत्न्या सत् पत्न्याः सत्याः भवत्याः यत् कर्तव्यं तत्र पत्नी सती यद् भवती कुर्यात्, पत्नीं सतीं भवतीं, पत्न्या सत्या भवत्या इत्येवं वयं सर्वास्वपि विभक्तिषु प्रयोगं कर्तुं शक्नुमः। तथैव षष्टिविभक्तेः अपि प्रयोगं कर्तुं शक्नुमः। अस्तु तत्र तत्र तु भवान् केवलं विशेषणविशेषयोः केवलं विशेषणविशेष्यभावरूपेण उक्तं तत्र तावदेव। अस्तु धन्यवादः महोदय। अन्यः एकः प्रश्नः अस्ति। भवान् भवती भवत् शब्दः सर्वनामपदं नास्ति खलु? भवत् शब्दः वस्तुतः सर्वनामशब्दः न। अस्तु सर्वनामशब्दः नास्ति। अस्तु किमर्थं पृच्छामि, अत्र अभ्यासदर्शिनी इति पुस्तकम् अस्ति, तत्र पदानाम् आवलिः अस्ति, तत्र भवती शब्दः अपि अस्ति, अतः सम्बोधनं न भवति खलु? सर्वनामपदानां सम्बोधनरूपं न भवति, परन्तु भवति भवन् इति सम्बोधना भवति एव। न, तत्र सर्वनामशब्दानां सम्बोधनं न भवति इति कोऽपि नियमः नास्ति। सम्बोधनं तु भवितुम् अर्हति। यथा इदानीं सर्वशब्दः अस्ति, सर्वः सर्वौ सर्वे, हे सर्व इति तत्र सम्बोधनं महोदयायाः सम्पर्कः भग्नः इति दृश्यते। महोदय इदानीम् आमां श्रूयते महोदय। मया कियत्पर्यन्तं श्रुतं भवत्या? अस्तु, सर्वशब्दः तत्र यद्यपि सर्वनामशब्दः अस्ति, सर्वनामशब्देषु एव तस्य अन्तर्भावः, तस्य सम्बोधना प्रथमारूपम् अस्ति एव। हे सर्व, हे सर्वौ, हे सर्वे इत्येवं तत्र स्त्रीलिङ्गेऽपि हे सर्वे, हे सर्वे, हे सर्वाः, नपुंसकलिङ्गेऽपि तथैव पुल्लिङ्गवदेव रूपाणि। केषाञ्चन शब्दानां सम्बोधना प्रथमायां रूपाणि न सन्ति, यथा तच्छब्दः, अस्मच्छब्दः, युष्मच्छब्दः, इदं शब्दः इत्यादि। एतेषां शब्दानां सम्बोधना प्रथमारूपाणि न सन्ति। अतः तेन आधारेण वयं निश्चेतुं न शक्नुमः। आवश्यकं चेत् अहं स्पष्टीकृत्य वदामि, तस्य सर्वनामसंज्ञा अस्ति वा न वा इति अहं स्पष्टीकृत्य वदामि। अस्तु महोदय, धन्यवादः। केवलम् अहं त्वं शब्द, अस्मत् युष्मत् शब्द सम्बोधन नास्ति खलु? अस्मत् शब्द युष्मत् शब्द द्वयोः अपि सम्बोधन नास्ति। भवान् शब्द भवत्, नो हे भवत्। सत्यं न, भवत् तस्य शब्दस्य सम्बोधन प्रथमरूपाणि सन्ति एव। हे भवत्, भवन्तौ, हे भवत्, हे भवन्तं, हे भवन्तः, क्षम्यतां, हे भवान्, भवन्तौ, भवन्तः, हे भवन् इति स्यात्, हे भवन् इति स्यात्। भवन्तौ, भवन्तः, हे भवन्, हे भवन्तौ, हे भवन्तः। अतः तस्य तु सम्बोधनरूपाणि सन्ति एव। अन्यानि कानिचन पदानि, यथा तच्छब्दः, इदं शब्दः, एतेषामपि सम्बोधनारूपाणि न सन्ति। एतदहम् एकवारं स्पष्टीकृत्य वदामि। Kannan, I'm trying to unmute you. Can you also help? Okay. Yeah. Thank you.
Namaste, Mahodaya. नमस्ते महोदय. I have a general doubt, not Ah. concerning what lecture you had today. If you Okay. see, Trayovimshati Shlokat Paryantam, you have one Chandas. Then Yes. Tadanandaram Chadurvimshatya Shloka Arabhya Chandaha Vidyanam Charadi. Do you have any strict rule that it has to be one chanda only, or because even in Ramayana it says the Manishada Pradishtandam, that the chandas is what captured Valmiki's imagination. Then the entire Ramayana is cast in the same chandas. So here, up to that, No, there is no such rule. There is no such rule. Okay. तत्र तु कविः यस्य कस्यापि छन्दसः यस्य कस्यापि वृत्तस्य प्रयोगं कर्तुं शक्नोति. एतस्य विषयस्य कृते एतत् छन्दः अथवा एतद् वृत्तम् इत्यपि नियमः नास्ति. Even for the 24th shloka, the last padam is, I think, slightly going away from the chandas. If you see, सत्यम्. अत्र तु किञ्चित् मिश्रछन्दः इत्युक्ते सर्वे पादाः समानाः न सन्ति. विषमच्छन्दः इत्युच्यते. विषम अथवा विषमवृत्तम् इति. तत्र भगवद्गीतायामपि तत्र उदाहरणं वक्तव्यं चेत् द्वितीयाध्याये किं तस्य आरम्भमेव विस्मरामि. कतरन्नो गरीयो श्रेयो भोक्तुं भैक्ष्यमपीह लोके अत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. अत्र अस्मिन् श्लोकेऽपि सर्वेषु पादेषु छन्दो नियमाः समानाः न सन्ति. एतत्तु महाभारते बहुत्र वयं पश्यामः. भगवद्गीतापि महाभारतस्यैव भागः इति कारणेन तत्रापि अस्ति. वयं महाभारते बहुत्र पश्यामः एतत्. Even in Ramayana Parayanam, you have certain shlokas with 3 padas and some others with 4 padas. Yes. So that's why we should not take it as pramanam for grammar as well as chandas. Okay. न तत्र कारणं ये एवं नियमान् कृतवन्तः ते सर्वेपि व्यासस्य अनन्तरम् आगताः. नियमकर्तारः, व्याकरणनियमकर्तारः, छन्दोनियमकर्तारः ते सर्वेपि, all the grammarians and all the scholars of छन्दस्, ते सर्वेपि व्यासात् अनन्तरं वाल्मीकेः अनन्तरम् आगताः. अतः तेषां नियमानाम् अनुसरणम् अत्र वयं न पश्यामः. अतः एतत् प्रमाणमपि न भवति. इदानीम् एतद् व्याकरणशुद्धं रूपम् इति वक्तुं महाभारतस्य कोऽपि शब्दः प्रमाणभूतः न भवति, अथवा महाभारतस्य कोऽपि श्लोकः छन्दसा निमित्तमपि प्रमाणभूतं न भवति. Okay, धन्यवादः. अस्तु महोदय. अस्तु. तर्हि समापयामः. अस्तु. शान्तिमन्त्रं वदामि. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्तिः. धन्यवादः महोदय.
धन्यवादः। धन्यवादः। धन्यवादः महोदय। शुभरात्रिः सर्वेभ्यः। शुभरात्रिः। शुभरात्रिः। शुभरात्रिः।